सर्वेषां स्वागतम्। अहमस्मि श्रीमिता मुखोपाध्यायः वर्धमान विश्वविद्यालयस्य अंतर्गत काल्ला महाविद्यालयस्य एकं प्रशिक्षणार्थी। अद्य अस्माकं पाठ एव अष्टम श्रेण्या अंतर्गत अस्माकं देशः इति। भारतभूमिः अस्माकं देशः अर्थात् अस्माकं देशस्य नाम एव भारतवर्षः। वयं सर्वे जानामि भारतवर्षस्य प्राचीनं नाम एव आर्यावर्तः इति। भारतवर्ष शब्द अत्र सम्बन्धे षष्ठी विभक्ति भवति अर्थात् भारतवर्षस्य पुरा नाम एव आर्यावर्तः इति। करुणामयी माता इव देशोऽयं स्नेहेन अस्मान् चिरं पालयति अर्थात् अस्माकं देशः भारतवर्षः अस्माकं निकटे करुणामयी मातामेव स्नेहेन अस्मान् पालयति। अस्य उत्तरसीमानायाम् अनि नगाधिराज हिमालयः अर्थात् भारतवर्षस्य उत्तरसीमानायां नगाधिराज हिमालयः अस्ति। अत्र नगाधिराज शब्दस्य सन्धि एव नगयुक्त अधिराजः इति। मध्ये च राजते विन्ध्यपर्वतः मध्ये विन्ध्यपर्वतः अस्ति। राजते शब्दस्य अर्थ एव विराजते। पश्चिमे च सह्यशैलः पश्चिमे सह्यशैल अस्ति। सह्यशैल बङ्गभाषायां पश्चिमघाट पर्वतमाला इति नाम्ना अभिहितम्। दक्षिणे च भारतमहासागरः भारतमातुः चरणै नित्यं प्रक्षालयति अर्थात् दक्षिणे भारतमहासागरः अस्ति। भारतमहासागरः भारतमातुः चरणे नित्यं प्रक्षालयति। अत्र प्रक्षालयति शब्दस्य प्रत्यय एव प्रपूर्वक स्क्वाल् युक्त नीच् प्रत्यय युक्त लट् इति। सर्वे पश्यन्तु अत्र एकं मानचित्रमस्ति भारतवर्षस्य। सर्वे पश्यन्तु। हिमालयात् प्रवहति गंगा भारतमातुः कंठे रत्नमालावत् विलसति। हिमालयात् शब्द पंचमी विभक्ति सहयोगे भवति अर्थात् गंगा भारतमातुः कंठे रत्नमाला स्वरूप रत्नमालावत् विलसति। विलसति शब्दस्य अर्थ शोभते इति। अस्माकं देशे अनेकाः पर्वताः बहुश्च नद्यः बहूनि च गभीराणि वनानि सन्ति। सुजला सुफला शस्यश्यामला च भारतभूमि। अस्माकं भारतवर्ष शस्ये परिपूर्णम्। अत्र अनेका पर्वता नद्यः बहूनि गभीराणि वनानि सन्ति। अत्र मानचित्रेण गंगा नदी पश्यन्तु। अस्माकं देशः मनुष्यरत्नानपि आकारः। अस्माकं देशः मानवरत्नस्य आकारः। अत्र जाता श्रीरामकृष्णः बुद्धः अशोकः महात्मा गान्धी सुभाषचन्द्रः रवीन्द्रनाथ ठाकुरः विद्यासागरः जगदीशचन्द्रः प्रफुल्लचन्द्रश्चेत्यादयः महामानवाः अर्थात् कतिपयान् महामानवेषु नाम एव श्रीरामकृष्णः बुद्धः अशोकः महात्मा गान्धी सुभाषचन्द्रः रवीन्द्रनाथः विद्यासागरः जगदीशचन्द्रः प्रफुल्लचन्द्रः चेति। भारतभूमेः गौरवमय ऐतिह्य विश्वस्य विस्मयमावहति अर्थात् भारतभूमेः गौरवमय ऐतिह्य विश्वस्य विस्मयमावहति।
ভারতবর্ষস্য গৌরবময় ঐতিহ্য বিশ্বস্য বিস্ময়ং সৃষ্টতে। অত্র বিস্ময়মাবহতি শব্দস্য সন্ধি এব বিস্ময়ং যুক্ত আবহতি ইতি। অর্থাৎ অত্র পাঠেন ভারতবর্ষস্য সৌন্দর্যম ভারতবর্ষস্য গৌরবম বর্ণয়তে। ধন্যবাদম।